परमात्मने नमः। अथ पंचदशोऽध्यायः। पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधःशाखम् अश्वत्थम् प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वम् प्रसृता सस्यशाखा गुणा प्रविरिता विषयप्रवालः। अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्य तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यम्। तस्मिन् गता न निवर्तन्ति भूयः। अहमेव चाद्यं पुरुषं प्रपद्ये ततः प्रवर्ते प्रस्थिता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विरिक्तकामः। द्वन्द्वै विमुक्ता सुखदुःखसङ्गै गच्छन्त्यमूढाः पदमव्ययं तत्। न तद्भासरिते सूर्यः न शशाङ्को न पावकः यद्दत्ता न निवर्तन्ते। तद्धाम परमं मम ममेवांशो जीवलोके। जीवभूतः सनातनः मनःषष्ठानि इन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामहेश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। आप सबका बहुत बहुत धन्यवाद।